जयतु श्रीरामः। वयमिदानीं पोरबन्दर् नामक ग्रामे स्थित जाम्बवतः गुहायाः सन्निधाने स्मः। प्रायः भागवते उक्तं वत् जाम्बवान् अत्र वासं करोति स्म इति। यदा कृष्णः अत्र गृहायां प्रविशति तदा कृष्णेन सह युद्धं कृत्वा तदनन्तरं स्वकन्यां समन्तकमणिम् अपि अयच्छदिति भागवते उक्तवत् अत्र लिखितमपि फलके वयं द्रष्टुं शक्नुमः। इदानीं तस्य वयं दर्शनं कुर्मः। जयतु श्रीरामः, जयतु भारतं, जयतु संस्कृतम्। गुजरात घूमने के लिए आए हैं। तीर्थ यात्रा।